श्रीगुरुभ्यो नमः। एवञ्च मीमांसकैः भाट्टैः गोपदस्य गोत्वे शक्तिः इति तन्मतं व्यवस्थापितं। तत्र तन्मतम् अनूद्य इदानीं निराकरणार्थं तन्मतस्य उपस्थापनमत्र क्रियते। न च वस्तुगत्या यद्गोत्वशक्तत्वं तज्ज्ञानस्य हेतुत्वे गोपदं जातिशक्तिमत् इत्येवं गोपदज्ञानादपि शुद्धगोत्वस्य अन्वयबोधापत्तिः। गोत्वत्वाद्यवच्छिन्न शक्तत्वप्रकारकज्ञानत्वेन तथात्वे च लाघवात् गोत्वावच्छिन्न शक्तताप्रकारकज्ञानत्वेनैव हेतुत्वं गोत्वत्वाद्यप्रवेशादिति वाच्यम्। तत्र गोत्वशक्तिस्वीकारपक्षे यः क्लेशः सः इदानीं सिद्धान्तिपक्षतः उद्भाव्यते। यत् गोत्वशक्तत्वं तज्ज्ञानस्य हेतुत्वे गोपदं जातिशक्तिमत् इत्येवं गोपदज्ञानादपि शुद्धगोत्वस्य अन्वयबोधापत्तिः। केवल गोत्वे गोपदस्य शक्तिज्ञानादपि किं भवतु, गोत्वविषयकशाब्दबोधः भवतु। गोपदज्ञान नाम गोत्वं गोपदशक्यं, गोत्वं गोपदशक्यम् इत्याकारक शक्तिज्ञानादपि शुद्धगोत्वस्य अन्वयबोधापत्तिः। तत्र गोत्वत्वावच्छिन्न शक्तत्वप्रकारकज्ञानत्वेन तथात्वे च गोत्वत्वम् अविषयीकृत्य गोत्वप्रकारेण तत्र भानं भवतु इति शङ्का कृता। जात्यखण्डोपाद्यतिरिक्तधर्माणां किञ्चिद्धर्मपुरस्कारेण भानम् इति नियमः वर्तते। अनुल्लिख्यमाने सति यदा जातेः उल्लेखः क्रियते तदा सा जातिः किञ्चिद्धर्मपुरस्कारेणैव तत्र भासते। एवञ्च इदानीं गोपदं गोत्वे शक्तम् इति यदा उच्यते अथवा गोत्वं गोपदशक्यम् इति यत् शक्तिज्ञानं स्वीक्रियते तादृशशक्तिज्ञाने गोत्वम् उल्लिख्यते, नाम गोत्वे गोपदस्य शक्तिः इति उच्यते। तर्हि गोत्वे गोपदस्य शक्तिः चेत् तच्च गोत्वं किञ्चिद्धर्मपुरस्कारेण भासते। सः धर्मः गोत्वत्वम्। एवञ्च गोत्वत्वाद्यवच्छिन्न शक्तत्वप्रकारकज्ञानत्वेन तथात्वे च लाघवात् गोत्वावच्छिन्न शक्तताप्रकारकज्ञानत्वेनैव हेतुत्वं गोत्वत्वाद्यप्रवेशात्। गोत्वत्वरूपेण गोत्वे शक्तिग्रहापेक्षया साक्षात् गोत्वप्रकारेण गविशक्तिग्रहे लाघवमस्ति। किं तद् लाघवम् इति चेत् प्रातः अस्माभिः चिन्तितरीत्या गोत्वं जातिः, गौः यदि शक्या भवति तत्र शक्यतावच्छेदकं गोत्वं भवति। तर्हि गोत्वेन नाम गोत्वविशिष्टतया गविशक्तिः यदा गृह्यते तदा गोत्वं स्वरूपतः भासते, न तु गोत्वत्वेन रूपेण। यदि गोत्वे शक्तिः गृह्यते, शक्तिज्ञाने च यदि गोत्वं विषयः, तदा किं भवति, गोत्वत्वेन रूपेण गोत्वं भासते। गोत्वत्वं नाम किम् इत्युक्तौ गवेतर असमवेतत्वे सति सकलगो समवेतत्वं। तर्हि गवेतर असमवेतत्वे सति सकलगो समवेतत्वं। गोत्वत्वं नाम किं, गवेतर असमवेतत्वे सति सकलगो समवेतत्वं। गोत्वत्वं नाम गवेतर असमवेतत्वे सति सकलगो समवेतत्वम्। इदानीं गवेतर असमवेतं भवति गोत्वम्, असमवेतत्वं गोत्वस्वरूपम्। असमवेतत्वं कुत्र अस्ति, गोत्वे अस्ति इति कृत्वा गोत्वत्वमपि गोत्वे अस्ति इति कृत्वा गोत्वत्वस्य गवेतर असमवेतत्वस्य
तथा च निखिलगोसमवेतत्वस्य च कुत्र सत्वात् गोत्वे सत्वात् गोत्वत्वमपि कुत्र अस्ति गोत्वे अस्ति अतः गोत्वत्वस्य निखिलगोसमवेतत्वस्य च समनैयत्यं भवति अतः अनयोः समनैयत्येन कयोः गोत्वत्वस्य निखिलगोसमवेतत्वस्य च समनैयत्यात् अभेदः अतः गोत्वत्वं नाम किं निखिलगोसमवेतत्वं गवेतरासमवेतत्वे सति निखिलगोसमवेतत्वम् अतः तादृश शक्यतावच्छेदककोटौ किं प्रविष्टं सकलगावः प्रविष्टाः भवन्ति सकलगोसमवेतत्वम् एव गोत्वत्वं तर्हि गोत्वत्वावच्छेदेन गोत्वे यदा शक्तिः गृह्यते तर्हि सकलगवां प्रवेशात् अत्यन्तगौरवं भवति अतः गोत्वत्वाद्यप्रवेशेन लाघवात् गोत्वाद्यवच्छिन्नशक्तताप्रकारकज्ञानत्वेनैव हेतुत्वं गोत्वावच्छिन्नशक्तताप्रकारक गोत्वावच्छिन्नगौः शक्य अथवा गोपदं गोत्वावच्छिन्नगविशक्तं गोपदं विशेष्यविधया भासते तत्र गोत्वावच्छिन्नगोशक्तत्वं शक्तं भवति पदं शक्तत्वं पदे अस्ति अतः गोपदं गोत्वावच्छिन्नगोशक्तं गविशक्तम् इति शक्तिज्ञानस्य कारणत्वस्वीकारे लाघवमस्ति इति नैयायिकः तत्र शङ्कते न च वाच्यम् इत्यनेन तदा सः वदति गोपदं गोत्वशक्तम् इत्याकारकज्ञानत्वेनैव हेतुतायां शुद्धस्यैव गोत्वस्य विषयितासम्बन्धेन शक्त्यंशे विशेषणत्वेन गोत्वत्वादिप्रवेशगौरवस्य असम्भवात् इदानीं किं क्रियते इत्युक्तौ गोपदं गोत्वशक्तम् इति स्वीक्रियते न तु गौः गोपदशक्या इति अनयोः विशेष्यविशेषणभाव वैलक्षण्यमस्ति गौः गोपदशक्या इति यदा उच्यते तदा विशेष्या भवति गौः विशेष्यतावच्छेदकं भवति गोत्वं यदा च गोपदं गविशक्तम् इति स्वीक्रियते अथवा गोत्वे शक्तम् इति स्वीक्रियते तदा गोपदं विशेष्यः भवति गोत्वशक्तत्वं प्रकारः प्रकारतावच्छेदककुक्षो गोत्वं भासते प्रविष्टमस्ति तर्हि प्रकारतया इदानीं गोत्वं यस्मात् भासते तत् स्वरूपतः भासते इति स्वीक्रियते तद् गोत्वं यदस्ति तत् स्वरूपतः नाम गोपदं गोत्वे शक्तम् इति शक्तिज्ञानं स्वीकृतं गोपदं गोत्वे शक्तम् इति शक्तिज्ञानं मीमांसकैः उपपाद्यते यदा गोत्वे शक्तम् इति उच्यते तदा गोत्वं तत्र प्रकारविधया भासते तच्च स्वरूपतः भासते न तु गोत्वत्वेन रूपेण तिष्ठं भवति वा न तु गोत्वत्वेन रूपेण नाम विशेषविधया किं भासते गोपदं तत्र प्रकारः कः केवलगोत्वन गोपदशक्तत्वं गोत्वशक्तत्वं किं प्रकारविधया भासते गोत्वशक्तत्वं तर्हि गोत्वं शक्तिः तन्निरूपकत्वञ्च तर्हि तदाश्रयत्वञ्च तर्हि गोत्वशक्तत्वं कुत्र अस्ति पदे अस्ति तर्हि गोत्वं कुत्र भासते शक्ति अंशे प्रकारविधया भासते शक्तिः आश्रयतासम्बन्धेन पदे भासते भवन्तः एव चित्रं कुर्वन्तु कथमस्ति अधः किं लेख्यं गोपदम् अधः गोपदं विशेष्यविधया भासते तत्र तदुपरि किमस्ति शक्तिः आश्रयतासम्बन्धेन शक्तिः तयोर्मध्ये सम्बन्धः आश्रयता तत्र शक्तिः तदंशे गोत्वं तर्हि सर्वतोपरि किं भासते गोत्वं भासते तर्हि किं जातं शक्त्यंशे शक्तिः कुत्र अस्ति पदे अस्ति तर्हि शक्तं शक्त्याश्रयः भवति पदं तर्हि पदं शक्तिः तदुपरि गोत्वं तर्हि शक्त्यंशे गोत्वं प्रकारविधया भासते शक्त्यंशे गोत्वं प्रकारविधया भासते तर्हि तद्यद्गोत्वं तत् स्वरूपतः भासते इति तैः उच्यते मीमांसकैः तद्गोत्वं स्वरूपतः भासते न तु स्वरूपतः इत्यस्य अर्थः ज्ञायते वा नाम किञ्चिद्धर्मं पुरस्कृत्य नाम गोत्वत्वेन रूपेण गोत्वस्य भानं न किन्तु गोत्वं स्वरूपतः भासते
ಗೋಪದಂ ಗೋತ್ವಶಕ್ತಂ ಇತ್ಯಾಕಾರಕ ಜ್ಞಾನತ್ವೇನೈವ ಹೇತುತಾಯಾಂ ಶುದ್ಧಸ್ಯೈವ ಗೋತ್ವಸ್ಯ ವಿಷಯಿತಾ ಸಂಬಂಧೇನ ಶಕ್ತ್ಯಂಶೇ ವಿಶೇಷಣತ್ವೇನ ಗೋತ್ವತ್ವಾದಿ ಪ್ರವೇಶ ಗೌರವಸ್ಯ ಅಸಂಭವಾತ್. ಅತಃ ಗೋತ್ವತ್ವ ಪ್ರವೇಶ ಪ್ರಯುಕ್ತಂ ಯದ್ ಗೌರವಮಾಸೀತ್ ತದ್ ಗೌರವಂ ನಾಸ್ತಿ, ಗೌರವಸ್ಯ ಅಸಂಭವಾತ್. ನಹಿ ಸಮವಾಯಾನ್ಯ ಸಂಬಂಧೇನ ಜಾತೇಃ ಪ್ರಕಾರತಾಯಾಂ ಧರ್ಮಾವಚ್ಛಿನ್ನತ್ವ ನಿಯಮಃ ಮಾನಾಭಾವಾತ್. ತತ್ರ ನಿಯಮಃ ಇತ್ಯನಂತರಂ ಏಕಂ ಕಾಮ ಭವತಿ ಚೇತ್ ಸಮ್ಯಕ್ ಭವತಿ, ಅವಾಗ ಕುಂಡಲಿತಂ ಭವತಿ ಚೇತ್ ಸಮ್ಯಕ್ ಭವತಿ, ಚಿಹ್ನಂ ಭವತಿ ಚೇತ್ ತರ್ಹಿ ಕಿಂ ಭವತಿ ಸಾಮಾನ್ಯ ಸಮವಾಯಾನ್ಯ ಸಂಬಂಧೇನ ಜಾತೇಃ ಪ್ರಕಾರತಾಯಾಂ ಧರ್ಮಾವಚ್ಛಿನ್ನತ್ವ ನಿಯಮಃ ನಹಿ ನಾಸ್ತಿ. ಇದಾನಿಂ ಜಾತಿಃ ಯಾ अस्ति सा नियमेन समवायसम्बन्धेन प्रकारविधया भासते. घटे घटत्वं केन सम्बन्धेन अस्ति? समवायसम्बन्धेन वर्तते. समवायसम्बन्धेन घटे घटत्वं यद् भासते तद्घटत्वं स्वरूपतः भासते. अतः नियमः कः इत्युक्तौ समवायसम्बन्धेनैव जातिः स्वरूपतः भासते. समवायसम्बन्धेनैव जातिः स्वरूपतः भासते. समवायभिन्न अन्यसम्बन्धैः जातिः स्वरूपतः न भासते इति कश्चन नियमः कृतः अस्ति. तादृशनियमः नास्ति इति इदानीम् उच्यते. इदानीं प्रकृते शक्त्यंशे प्रकारतया किं भासते? गोत्वं. तर्हि शक्तौ गोत्वं केन सम्बन्धेन भासते इत्युक्तौ विषयितासम्बन्धेन भासते. तर्हि विषयितासम्बन्धेन शक्त्यंशे गोत्वं यद्विशेषणमस्ति तर्हि समवायभिन्नसम्बन्धः विषयितासम्बन्धः, समवायान्यसम्बन्धः विषयितासम्बन्धः. तादृशविषयितासम्बन्धेन तत्र किं भासते? गोत्वं भासते. तत्र गोत्वं भासते. परन्तु नियमः कः अस्ति? समवायान्यसम्बन्धेन तस्य स्वरूपतः भानं नास्ति इति नियमः वर्तते. अत्र तु भवता विषयितासम्बन्धेन समवायान्यविषयितासम्बन्धेन गोत्वं तत्र भासते इति भवता उच्यते. इति चेत् तादृशनियमभङ्गः भवति खलु? इति चेत् न हि नियमः, तथा नियमः नास्त्येव. समवायान्यसम्बन्धेन सा स्वरूपतः न भासते इति नियमः नास्ति. समवायभिन्नसम्बन्धेनापि सः स्वरूपतः भासते. समवायभिन्नसम्बन्धेनापि सः स्वरूपतः भासते. मानाभावात् इति उक्तं. तस्य विवरणं क्रियते, इतोपि विवरणं क्रियते. कुत्र दृष्टमस्ति? समवायभिन्नसम्बन्धेन जातिः स्वरूपतः भासते इति कुत्र दृष्टम् इति चेत् अयं गौः इत्यादि व्यवसायोत्तरम् इमं गोत्वेन जानामि इत्याकारके तस्य ज्ञाततालिङ्गक अनुमाने अनुव्यवसाये वा व्यभिचारात् प्रागनुपस्थित्या गोत्वत्वादेः तत्र उपनय अयोगात्. इदानीं व्यवसायः भवति. व्यवसायः नाम ज्ञानं. कीदृशज्ञानम्? अयं गौः इति ज्ञानं. तत्र अयं गौः इति प्रथमे क्षणे ज्ञानं जातं. तर्हि तादृशज्ञाने कः विषयः? गौः, समवायः, गोत्वं. गौः तत्र विशेष्यविधया भासते. समवायसम्बन्धः तेन तत्र गोत्वं प्रकारविधया भासते तेन सम्बन्धेन. तर्हि व्यवसाये गौः, समवायः, गोत्वं विषयः. तादृशव्यवसायानन्तरं किं भवति? अनुव्यवसायः जायते. गां जानामि अथवा गौः गोत्वेन जानामि. गां गोत्वेन जानामि. गां गोत्वेन जानामि इति अनुव्यवसायः जायते. तादृश अनुव्यवसायः नाम किं? व्यवसायविषयकज्ञानम् अनुव्यवसायः. अनुव्यवसायः नाम किं? व्यवसायविषयकं ज्ञानम् अनुव्यवसायः. तर्हि व्यवसायविषयकज्ञानं यद्वर्तते अनुव्यवसायरूपं ज्ञानं, तस्मिन् ज्ञाने किं किं भासते इति अस्माभिः एकदा द्रष्टव्यम्. अनुव्यवसाये कः कः पदार्थः भासते इति. अहं गां जानामि. अहं गां जानामि. अस्य कः अर्थः? अहं गोविषयकज्ञानवान्.
अहं गोविषयकज्ञानवान्, जानामि इत्युक्तो ज्ञानवान् इत्यर्थः। तर्हि अत्र पदार्थाः कथं भासन्ते इति एकदा स्पष्टं दृष्टं चेत् सौकर्यं भवति। अहम् इत्युक्तो आत्मा, अस्मदर्थः भवति आत्मा। तर्हि सः सर्वतः विशेष्यविधया भासते, अधः भासते, तस्य उपरि ज्ञानं भासते। आत्मनि ज्ञानमस्ति, समवायसम्बन्धेन तत्र ज्ञानं वर्तते। अहं ज्ञानवान् इत्युक्तो अहं पदार्थः, तदुपरि ज्ञानं भासते। ज्ञाने विषयः भवति गोत्वं समवायः गौः। ज्ञाने कः विषयः भवति? गोत्वं समवायः गौः। नाम व्यवसाये यः विषयः आसीत् तादृशव्यवसायविषयकम् इदं ज्ञानमिति कृत्वा व्यवसाये यद्यद्भासते तत्सर्वमपि अनुव्यवसाये अपि भासते। तत्सर्वमपि अनुव्यवसाय। कुतः? व्यवसायविषयकज्ञानं, व्यवसायविषयकज्ञानं यस्मात्, तस्मात् किं जातं? गां जानामि इति यदा तत्र अनुव्यवसायः भविष्यति तादृशज्ञाने किं भासते? गोत्वं समवायः गौः, पदार्थत्रयमपि ज्ञानांशे भासते। केन सम्बन्धेन भासते? विषयतासम्बन्धेन। नाम पूर्वज्ञाने यः विषयः, व्यवसाये यः विषयः गौः, गोत्वं समवायः गौः, एतत् त्रितयमपि अनुव्यवसाये आत्मांशे प्रकारीभूतं यज्ञानं तस्मिन् ज्ञाने विषयतासम्बन्धेन एतत् त्रितयमपि भासते इति स्थितिः अस्ति। तर्हि तादृश अनुव्यवसाये ज्ञानांशे यत् एतत् त्रितयं भासते, गोत्वं समवायः गौः इति, तत्र गोत्वं कथं भासते? स्वरूपतः एव भासते। तत्र गोत्वं स्वरूपतः एव भासते। एवञ्च ज्ञानांशे अहं गां जानामि, अहं गां गोत्वेन जानामि इति अनुव्यवसाये अनुव्यवसायविषयीभूतं यज्ञानम्, आत्मनि प्रकारविधया भासमानं यज्ञानं, तत्र ज्ञाने गोत्वं विषयतासम्बन्धेन भासते, स्वरूपतः एव भासते इति नैयायिकसम्मतमिदं। नैयायिकेनापि इदम् अङ्गीक्रियते। गदाधरभट्टाचार्यैः व्यधिकरणग्रन्थे अर्थात् चतुर्दशलक्षणिग्रन्थे निरूपितञ्च इदं। प्रायः कूटघटितलक्षणेपि इदमागतमस्ति। कूटघटितलक्षणे द्वेधा अयं विषयः तत्र भट्टाचार्यैः निरूपितः अस्ति। अतः नैयायिकसम्मतः अयं विषयः। अतः समवायातिरिक्तविषयतासम्बन्धेन, समवायभिन्नविषयतासम्बन्धेन ज्ञानांशे गोत्वं स्वरूपतः भासते इत्यङ्गीकृतमेव भवद्भिः। कथमत्र भवता अयं नियमः क्रियते? समवायसम्बन्धेनैव जातिः स्वरूपतः भासते, समवायसम्बन्धेनैव जातिः स्वरूपतः भासते इति नियमः अस्ति इति भवता कथमुच्यते इति मीमांसकः नैयायिकं प्रति पृच्छति। अतः तथा नियमः कर्तुं न शक्यते। भवता एव तादृशनियमस्य परित्यक्तत्वात् अनुव्यवसाये ज्ञानांशे गोत्वस्य जातेः विषयतासम्बन्धेन स्वरूपतः भानाङ्गीकारात्। स्पष्टमिदानीम्? अतः अयं गौः इत्यादि व्यवसायोत्तरम् इमं गोत्वेन जानामि इत्याकारके तस्य ज्ञाततालिङ्गक अनुमाने अनुव्यवसाये वा व्यभिचाराच्च इति। एवञ्च किं जातम्? एवञ्च अनुव्यवसाये इदानीं सा जातिः प्रकारविधया भासते। अतः जातिः या वर्तते सा किञ्चित् धर्मपुरस्कारेणैव भासते। नाम गोत्वं गोत्वत्वेनैव भासते इति नियमः नास्ति। तर्हि गोत्वत्वम् अविषयीकृत्यापि गोत्वं स्वरूपतः तत्र भासते, गोत्वं स्वरूपतः भासते इति इदानीं भवतापि स्वीकृतमेव। इति कृत्वा इदानीम् अत्र अनुमाने इति उक्तं, ज्ञाततालिङ्गक अनुमाने वा इति उक्तं। ज्ञाततालिङ्गक अनुमाने वा इति कुतः उक्तम् इति चेत् भाट्टमते ज्ञानम् अतीन्द्रियं, भट्टमते ज्ञानम् अतीन्द्रियं, ज्ञानस्य प्रत्यक्षं न भवति। इदानीम् अनुव्यवसायः नाम किं? ज्ञानस्य प्रत्यक्षमेव। अहं ज्ञानवान् इत्युक्तौ ज्ञानस्य प्रत्यक्षमेव, परन्तु भट्टः वदति ज्ञानस्य तत्र प्रत्यक्षं न भवति, ज्ञानस्य प्रत्यक्षं न भवति। तर्हि ज्ञानस्य प्रत्यक्षं न भवति चेत् ज्ञानं तत्र अनुमीयते इति उच्यते। ज्ञानम् अनुमीयते।
ज्ञाततारूपहेतुना ज्ञानं तत्र अनुमीयते। तर्हि तादृश अनुमाने वा इति, तादृश अनुमाने अपि तादृश अनुमितौ अपि इदानीं जातिः स्वरूपतः भासते। अतः उक्तं व्यभिचाराच्च। व्यभिचाराच्च इत्युक्तौ समवायसम्बन्धभिन्नसम्बन्धेनापि तत्र जातेः स्वरूपतः भानस्य दृष्टत्वात् तादृशनियमस्य अत्र व्यभिचारः भवति, नियमस्य परित्यागः भवति इति। एतेन जातेः निरवच्छिन्नप्रकारत्वस्य समवायसंसर्गावच्छिन्नत्व नियमात् केवलस्य गोत्वादेः शक्त्यंशे विषयतया सुबर्थकर्मत्वांशे च परम्परया प्रकारत्वायोगः इत्यपि प्रत्युक्तम्। एतेन किं प्रत्युक्तं? जातेः निरवच्छिन्नप्रकारत्वस्य, जातिः निरवच्छिन्नप्रकारः, निरवच्छिन्नप्रकारः इत्युक्तौ तत्र कश्चन प्रकारविधया न भासते। निरवच्छिन्नप्रकारत्वस्य समवायसंसर्गावच्छिन्ननियमात्, समवायसंसर्गेनैव निरवच्छिन्ना प्रकारता जातिनिष्ठा इति यः नियमः सः परित्यक्तः इति प्रत्युक्तम्। उक्तस्थले एव व्यभिचारात्। न चैवं कालः गौः पदं गौः इत्यादि प्रत्ययः अपि प्रमा स्यात्। कालिकादिसम्बन्धेन गोत्वादिमति, कालिकादिसम्बन्धेन तत्प्रकारत्वाद् इति वाच्यम्। कालिकादिसम्बन्धेन गोत्वादेः प्रामाण्यस्य गोत्वत्वाद्यवच्छिन्नप्रकारतागर्भत्वेन तादृशमतेः प्रमात्व अयोगात्। तत्र कालः गौः इत्यत्र कालिकेन पदं गौः इत्यत्र स्वशक्तत्वसम्बन्धेन गोत्वं प्रकारविधया भासते। कालः गौः इत्यत्र काले गौर्भासते, तदंशे च गोत्वं भासते। तर्हि कालिकसम्बन्धेन काले गोत्वं भासते। तथा च पदं गौः इत्यत्रापि स्वशक्तत्वसम्बन्धेन पदे गोत्वं भासते। अतः इत्यादिप्रत्ययः अपि प्रमा स्यात्। कालिकसम्बन्धेन गोत्वादिमति, कालिकसम्बन्धेन तत्प्रकारत्वात् इति न च वाच्यं। कुतः? कालिकादिसम्बन्धेन गोत्वादेः प्रामाण्यस्य गोत्वत्वाद्यवच्छिन्नप्रकारता गर्भत्वेन तादृशमतेः प्रमात्व अयोगात्। तत्र गोत्वं केन रूपेण तत्र भासते, केन सम्बन्धेन भासते? कालिकसम्बन्धेन भासते। काले गोत्वं यदा कालिकसम्बन्धेन कालांशे भासते तदा तत् गोत्वत्वप्रकारेणैव तत्र भासते। गोत्वत्वाद्यवच्छिन्नप्रकारता गर्भत्वेन तादृशमतेः प्रमात्व अयोगात्। अतः तज्ज्ञानं प्रमा न भवति। अन्यथा घटत्वजातेः संस्थानसमवेतत्वमते संयोगः घटः इत्यादि प्रतीतेः समवायेन प्रमात्वस्य दुर्वारतापत्तेः। शब्दस्य इव प्रत्यक्षस्यापि कालः गौः इत्यादिबोधस्य नियमतः गवाद्यभेदावगाहित्वेनैव अप्रमात्वसम्भवाच्च इति भट्टमतानुवर्तिनः इति एतावत्पर्यन्तं भट्टमतस्य अनुवादः कृतः, पूर्वपक्षानुवादः कृतः। इदानीं कैश्चित् घटः नाम किम् इत्युक्तौ संस्थानविशेषः इति स्वीक्रियते। संस्थानविशेषः इत्युक्तौ अवयवसंयोगः। अवयवसंयोगविशेषः इति यैः स्वीक्रियते तादृश तर्हि घटत्वं कुत्र भवति? संस्थानसमवेतं भवति। संस्थानसमवेतं भवति। संस्थानं नाम कपालद्वयसंयोगः, अवयवसंयोगविशेषः एव संस्थानं। तर्हि अवयवसंयोगविशेषः संस्थानं, तत्समवेतत्वं कुत्र? घटत्वे। एवञ्च घटत्वादिजातेः संस्थानसमवेतत्वमते संयोगः घटः इत्यादिप्रतीतेः, संयोगः घटः इत्यादिप्रतीतेः समवायेन प्रमात्वस्य दुर्वारतापत्तेः। एवञ्च शब्दस्य इव प्रत्यक्षस्यापि कालः गौः इत्यादिबोधेन नियमेन गवाद्यभेदावगाहित्वेनैव अप्रमात्वसम्भवाच्च इति। अतः भट्टमते जातौ शक्तिः स्वीकृता, जातौ शक्तिस्वीकारे च तस्य स्वरूपतः भानं न स्यात्, गोत्वत्वप्रकारेण घटत्वत्वप्रकारेण तस्य भानं स्यादिति या आपत्तिः, सा आपत्तिरपि परिहृता तैः। कुतः? तत्र गोपदं
गोत्वे शक्तम् इति शक्तिज्ञानं स्वीकृत्य गोत्वस्य स्वरूपतः भानम् अङ्गीकर्तुं शक्यते। न तत्र समवायातिरिक्तसम्बन्धेन तस्य भानं न भवति इति मध्ये शङ्का आगता। तत्र समाहितं समवायातिरिक्तसम्बन्धेन गोत्वस्य जातेः स्वरूपतः भानमपि प्रामाणिकमेव। दृष्टञ्च इदम् अनुव्यवसाय ज्ञाततालिङ्गक अनुमानादिषु, अतः सः नियमः नास्ति। एवञ्च सम्बन्धान्तरेण यत्र गोत्वं भासते कालिकादिसम्बन्धेन तत्र गोत्वत्वेनैव भासते, स्वरूपतः तु न भासते इति तेषां पूर्वपक्षस्य सारांशः। तस्य इदानीं खण्डनं क्रियते। तन्मन्दम् विनाप्याक्षेपं गामानय इत्यादितः गवादिकर्मताकत्वेन आनयनादेः अन्वयबोधस्य आनुभाविकत्वात्। तत्र नैयायिकः वदति आक्षेपं विनैव अर्थापत्तिप्रमाणं विनैव गामानय इत्यादितः गवादिकर्मताकत्वेन आनयनादेः बोधः आनुभाविकः। गवानयनं यद्वर्तते गवादिकर्मताकम् आनयनम् इति बोधः जायते। तत्र मध्ये गोः उपस्थित्यर्थम् अर्थापत्तेः तत्र अपेक्षा नास्ति। गौर्गच्छति इत्यादौ शुद्धगोत्वे गतिमत्वाद्यन्वयस्य अनुभवेन अस्पर्शात्। गौर्गच्छति इत्यत्र गोशब्देन गोत्वं यदि उपस्थापितं स्यात्, गोशब्देन यदि गोत्वम् उपस्थापितं स्यात् तादृशगोत्वे च गतिमत्वं बाधितं। गोत्वं तत्र कदाचिदपि अनुभवेन न विषयीक्रियते, कदाचिदपि अनुभवेन न विषयीक्रियते। अनुभवेन अस्पर्शादिति उक्तम्। अनुभवेन अस्पर्शादित्यस्य कः अर्थः? अविषयीकरणात्। अनुभवेन अनुभवः कदाचिदपि तं विषयं न स्पृशति। गोत्वत्वाद्यनुपस्थित्या च गोत्वं गच्छति इत्याद्यनुभवस्य असम्भवात्। गोत्वत्वाद्यनुपस्थित्या च गोत्वत्वं यदा अनुपस्थितं भवति तदा गोत्वं गच्छति इत्याद्यनुभवस्य असम्भवाच्च। गोत्वस्य भानं कदाचित् भवेन्नाम भवति चेदपि तस्य गोत्वत्व अभानदशायां तु न भवति। गोत्वत्वं यदि गृहीतं चेत् गोत्वत्वं तस्मिन् ज्ञाने विषयश्चेदेव गोत्वं तत्र भासते। गोत्वत्वम् अविषयीकृत्य अप्रकारीकृत्य शुद्धगोत्वस्य ज्ञानं तु सुतरां न सम्भवति। अनुव्यवसायतः स्वरूपतः भानं भवति कदा इत्युक्तौ तत्र अनुल्लिखिते एव। तत्र इदानीं गोत्वं जानामि इति यद्वर्तते तत्र गोत्वस्य तत्र भानं वर्तते, स्वरूपतः एव भानमस्ति, परन्तु तत्र उल्लेखः नास्ति। नाम ज्ञानलक्षणाप्रत्यासत्या तत्र भवितुमर्हति। इदानीं व्यवसायः नाम ज्ञानं, व्यवसायः एव प्रत्यासत्तिः अनुव्यवसाये। अतः तादृशव्यवसायरूपप्रत्यासत्या यदा अनुव्यवसायः जायते तदा व्यवसायस्य कः स्वभावः? स्वस्मिन् ये विषयाः गोत्वं समवायः गौः तम् अग्रिमज्ञाने अवभासयति इति कृत्वा गोत्वभानं तत्र स्वरूपतः सम्भवति। इदानीं तु पदात् बोधः अस्ति, गोपदात् बोधः। यदा गोपदात् बोधः तादृशशक्तिज्ञाने च गोत्वं प्रकारतया भासते, गोत्वं प्रकारतया भासते। गोपदं गोत्वे शक्तम् इति तदा गोत्वं किञ्चित् धर्मपुरस्कारेणैव भासते। अन्यथा किं स्यात्? निष्प्रकारतावच्छेदकज्ञानम् इदं स्यात्। इदं ज्ञानं कीदृशं स्यात्? तावच्छेदककं नाम प्रकारतावच्छेदकशून्यं ज्ञानम् इदं स्यात्। प्रकारतावच्छेदकम् अत्र किमपि नास्ति। प्रकारः अस्ति गोत्वं, प्रकारता गोत्वे, प्रकारतावच्छेदकं गोत्वत्वम् इति वक्तव्यं। परन्तु गोत्वत्वं यदि न भासते चेत्, गोत्वत्वं यदि न भासते चेत् इदं ज्ञानं कीदृशं भवति? निष्प्रकारतावच्छेदककं भवति। निष्प्रकारतावच्छेदककं द्वितीयककारः बहुव्रीहो कप्रत्ययः। अतः गोत्वत्वाद्यनुपस्थित्या च गोत्वं गच्छति इत्यादौ अनुभवस्य असम्भवात्। अन्यच्च तेन किमुक्तं? गोत्वं कर्मत्वे कथमन्वेति इत्युक्तं? स्वाश्रयवृत्तित्वसम्बन्धेन अन्वेति इति मीमांसकेन उक्तमासीत्। गोत्वं कर्मत्वे बाधितं केन सम्बन्धेन? वृत्तित्वसम्बन्धेन बाधितं चेदपि स्वाश्रयवृत्तित्वसम्बन्धेन अन्वयः सम्भवति इति उक्तं। तत्र समाधानमुच्यते
स्वाश्रयवृत्तित्वसम्बन्धेन गतिमत्वादिहेतुना गवादौ साक्षात् सम्बन्धेन गतिमत्वाद्याक्षेपस्य व्यभिचारा इति व्यभिचारादिदोषेण दुश्शक्यत्वाच्च। एवञ्च किं जातं स्ववृत्तित्वसम्बन्धेन गतिमत्वस्य हेतुना इति। नाम गतिमत्वे गौः गच्छति इत्यत्र अथवा गाम् आनय इत्यस्मिन् स्थले गोपदोत्तरं कर्मत्वमस्ति। कर्मत्वे साक्षात् सम्बन्धेनैव तत्र किं भवति अन्वयः अनुभाविकः अस्ति। गोः साक्षात् सम्बन्धेन अधेयतासम्बन्धेन वृत्तित्वसम्बन्धेनैव तत्र अन्वयः अनुभाविकः, न तु स्वाश्रयवृत्तित्वरूपपरम्परासम्बन्धेन। स्वाश्रयवृत्तित्वरूपपरम्परासम्बन्धेन अन्वयः न आनुभाविकः। शाब्दबोधे कदाचिदपि तथा न भासते। गोनिष्ठं कर्मत्वम् इत्येव भासते, न तु गोत्वाश्रयवृत्तिकर्मत्वम् इति। गामानय इत्यत्र गोनिष्ठकर्मताक आनयनम् इत्येव शब्दबोधः भवति, न तु गोत्वाश्रयवृत्तिकर्मताकम् आनयनम् इति। अतः तादृश परम्परासम्बन्धेन न विषयः, किन्तु साक्षात् सम्बन्धेनैव इति कृत्वा व्यभिचारादिदोषेण दुश्शक्यत्वाच्च। एतेन कर्मत्वादौ गोत्वादेः स्वाश्रयवृत्तित्वसम्बन्धेन अन्वयबोधोत्तरं कर्मत्वस्य गोवृत्तित्वं विना गोत्ववृत्तित्वम् अनुपपन्नम् इत्यनुपपत्तिधीसहकृतेन गाम् इत्यादिवाक्येनैव कर्मत्वं गवीयम् इत्यौपादानिकगवादिव्यक्तिबोधः इति श्रीकरमतमपि अनादेयम्। तत्र कर्मत्वादौ यदा गोत्वस्य अन्वयः वक्तव्यः, कर्मत्वे गोत्वस्य अन्वयः वक्तव्यश्चेत् केन सम्बन्धेन अन्वयः? स्वाश्रयवृत्तित्वसम्बन्धेन। तर्हि स्वाश्रयवृत्तित्वसम्बन्धेन गोत्वस्य कर्मत्वे यदि अन्वयः वक्तव्यः, तर्हि गोत्वस्य आदौ गवि अन्वयः अपेक्षते। गवि यदि कर्मत्वं भवति चेदेव, गवि यदि कर्मत्वं नाम गोसमवेतं यदि कर्मत्वं, गोवृत्ति यदि कर्मत्वं, समवेतं न भवति किन्तु स्वरूपसम्बन्धेन वृत्ति भवति। अतः गोवृत्तित्वं यदि कर्मत्वे यदि पूर्वं ज्ञातं, तदा एव गोत्ववृत्तित्वं ज्ञातुं शक्यते। स्वाश्रयवृत्तित्वसम्बन्धेन गोत्वस्य तत्र कर्मत्वे अन्वयः वक्तुं शक्यते। कुतः? स्वाश्रयवृत्तित्वं सम्बन्धे इदानीं किं प्रविष्टमस्ति? स्वम् आश्रयः वृत्तित्वं। तर्हि आश्रयः कः? गौः। तादृशगोवृत्तित्वं पूर्वं ज्ञातव्यं। गोवृत्तित्वज्ञानेन विना गोत्वस्य कर्मत्वे अन्वयः न सम्भवति। गोवृत्तित्वज्ञानेन विना गोत्वस्य अन्वयः न सम्भवति। तर्हि इयमेव अत्र किमुच्यते? अर्थापत्तिः इत्युच्यते। गोवृत्तित्वज्ञानेन विना गोत्वस्य कर्मत्वान्वयान्यथानुपपत्या गोवृत्तित्वं कर्मत्वस्य कल्प्यते। किं? गोवृत्तित्व अन्यथानुपपत्या कर्मत्वस्य गोवृत्तित्वान्यथानुपपत्या कर्मत्वस्य किं कल्प्यते? गोत्ववृत्तित्वं, गोत्वाश्रयनिरूपितवृत्तित्वं कल्प्यते। तदेव उक्तवान्। कर्मत्वादौ गोत्वादेः स्वाश्रयवृत्तित्वसम्बन्धेन अन्वयबोधोत्तरं कर्मत्वस्य गोवृत्तित्वं विना, कर्मत्वस्य गोवृत्तित्वज्ञानेन विना गोत्ववृत्तित्वम् अनुपपन्नं। कर्मत्वस्य गोत्ववृत्तित्वम् अनुपपन्नम्। अतः किं जातम्? एतादृश अनुपपत्तिधीसहकृतेन, अनुपपत्तिप्रतिसन्धानेन गाम् इत्यादिवाक्येनैव कर्मत्वं गवीयम् इति तत्र ज्ञानं जायते। औपादानिकगवादिव्यक्तिबोधः भवति इति उक्तं। पार्ष्ठिकः तत्र तादृश अर्थापत्या गोः तत्र भानं भवति, व्यक्तिभानं भवति। व्यक्तिभाने जाते तादृशगोवृत्तित्वं कर्मत्वे इदानीम् उपपादयितुं शक्यते इति श्रीकरमतं वर्तते। एवञ्च तस्य कः आशयः इत्युक्तौ प्रमाणद्वयं मिलित्वा इदं ज्ञानं जायते। किं तत् प्रमाणद्वयम्? एकञ्च शब्दप्रमाणम्, अपरप्रमाणञ्च अर्थापत्तिः। शब्द अर्थापत्ति उभाभ्यां मिलित्वा ईदृशं ज्ञानं जायते। गोवृत्तिकर्मत्वम् इति ज्ञानं जायते इति
श्रीकरमतस्य अभिप्रायः वर्तते। तत्र तस्य निराकरणं क्रियते। मिथः विरुद्धाभ्यां शब्दत्व अर्थापत्तित्वाभ्याम् अवच्छिन्नबोधस्य अलीकत्वेन शब्दानुपपत्तिभ्यां संभूय तथाविध औपादानिकबोधस्य जनन अयोगाच्च। इदानीं शब्दः किं करोति? इदानीं गाम् इत्यत्र गोपदं प्रयुक्तम् अम्पदं च वर्तते। तर्हि गाम् इत्यत्र गोपदेन गोत्वम् उपस्थापितम्, अम्प्रत्ययेन कर्मत्वम् उपस्थापितं। तर्हि शब्दस्य अत्र किं कार्यमस्ति इत्युक्तौ शब्दः किं करोति? गोत्वनिष्ठं कर्मत्वम् इति बोधयति। गोत्वनिष्ठं कर्मत्वम् इत्यंशं कः बोधयति? शब्दः बोधयति। यदा शब्देन गोत्वनिष्ठं कर्मत्वम् इति बोधनीयं तर्हि गोत्वनिष्ठत्वं कर्मत्वस्य केन सम्बन्धेन? स्वाश्रयवृत्तित्वसम्बन्धेन। तादृशस्वाश्रयवृत्तित्वञ्च कर्मत्वस्य गोवृत्तित्वं विना न सम्भवति इति इदानीम् अर्थापत्तिः आगता। अतः गोवृत्तित्वं केन गृह्यते? अर्थापत्तिप्रमाणेन। गोत्ववृत्तित्वांशः केन गृह्यते? शब्दप्रमाणेन। तर्हि शब्दरूपप्रमाणम् अर्थापत्तिरूपप्रमाणम् एतत् प्रमाणद्वयं सम्मील्य, एतत् प्रमाणद्वयं मिलित्वा तत्र किं बुध्यते? गोवृत्तिकर्मत्वं, गोनिष्ठं कर्मत्वम् इति बोधः भवति इति आशयः। तत्र उक्तम् एतद् उभयमपि विरुद्धमस्ति। शाब्दत्वम् अर्थापत्तित्वम् इति एतदुभयमपि किं? विरुद्धम्। एतादृशविरुद्धद्वयं यद्वर्तते तादृशविरुद्धाभ्याम् एतादृशधर्माभ्याम् एकं ज्ञानम् औपादानिकम् इति ज्ञानं नैव सम्भवति। कुतः? शब्दत्वं शब्दे अस्ति, तज्जन्यबोधः शाब्दबोधः, शाब्दबोधत्वं शाब्दत्वमिति शाब्दबोधे एव अस्ति, शाब्दबोधत्वमिति शाब्दबोधे एव अस्ति। अर्थापत्तित्वञ्च अर्थापत्तौ अस्ति। अतः शाब्दत्वम् अर्थापत्तौ नास्ति, अर्थापत्तित्वं शाब्दे नास्ति। अतः परस्परविरहिणौ एतौ धर्मौ, अतः परस्परविरुद्धौ एतौ धर्मौ। तादृशविरुद्धाभ्यां धर्माभ्याम् एतादृश औपादानिकं किञ्चित् जायते इति यत्तन्मतं तत् अयुक्तमेव। मितः विरुद्धाभ्यां शाब्दत्व अर्थापत्तित्वाभ्याम् अवच्छिन्न बोधस्य अलीकत्वेन, अलीकत्वेन इत्यस्य अप्रसिद्धत्वेन इत्यर्थः, अप्रामाणिकत्वेन इत्यर्थः। अलीकत्वं नाम अलीकत्वेन अप्रामाणिकत्वेन शब्दानुपपत्तिभ्यां, शब्दरूपप्रमाणम् अनुपपत्तिरूपप्रमाणं, तादृशशब्द अनुपपत्तिरूपप्रमाणाभ्यां सम्भूय तथाविध औपादानिकबोधस्य जनन अयोगाच्च। तथाविध औपादानिकबोधस्य जनन अयोगात्, औपादानिकः बोधः तत्र न भवति इति श्रीकरमतं निराकृतं। तत्र श्रीकरग्रन्थः तथा इदानीं नोपलभ्यते, परन्तु ग्रन्थकारैः क्वचित् तस्य मतस्य उल्लेखस्तु क्रियते। शक्तिवादग्रन्थेऽपि भट्टाचार्यैः परिशिष्टकाण्डे श्रीकरमतम् अनूद्य निराकृतमस्ति। निराकरणार्थमेव तन्मतं स्वीकृतम् इति कृत्वा तन्मतम् इदानीं प्रसिद्धं जातमस्ति श्रीकरमतम् इति। यत्तु केचन ग्रन्थाः एवमेव भवन्ति, नाम तथा प्रवाहः अस्ति अयं सारस्वतप्रपञ्चे। अनेके ग्रन्थाः, अनेकानि मतानि, अनेके अभिप्रायाः तस्य आचार्यस्य तत्र प्रकटिताः भवन्ति। परन्तु यदि तत् प्रबलं सयुक्तिकञ्चेत् तत् प्रवाहे तिष्ठति, सयुक्तिकञ्चेत् तत् प्रवाहे तिष्ठति। यदि तत्र युक्तिः नास्ति, तथा तत्र यदि दार्ढ्यं नास्ति, तत् प्रवाहात् स्वयमेव शनैः शनैः बहिर्गच्छति। अतः एते ग्रन्थाः शतशतवत्सरानन्तरमपि अस्मत्पर्यन्तं प्राप्तम् इत्युक्तौ तथा अस्य माहात्म्यं वर्तते। यत्तु गौर्जायते गौर्नश्यति इत्यादौ सर्वत्र गोत्वादिजातिशक्तेन एव गवादिपदेन लक्षणया गोत्वादिविशिष्टा व्यक्तिः बोध्यते। व्यक्तीनां बहुत्वेन अन्यलभ्यत्वेन च तत्र शक्तेः अकल्पना तत्पर्यानुपपत्तेः अपि लक्षणायां बीजत्वात्। यत्तु इत्यनेन मण्डनाचार्यमतं, मण्डनमिश्रमतं तत्र उपपाद्यते। तत्र गौः, गोशब्देन अत्र गोत्वमेव बुध्यते।
गौर्जायते गौर्नश्यति इत्यादि प्रयोगः यस्माद् वर्तते, व्यवहारः यस्माद् वर्तते, तस्मात् तत्र सर्वत्र गोत्वादिजातिशक्तेनैव वस्तुगत्य गोत्वे एव शक्तिः वर्तते, गोत्वजातिशक्तेनैव गवादिपदेन लक्षणया गोत्वादिविशिष्टा व्यक्तिः बोध्यते इति। पूर्वं यद्मतमासीत् तन्मते अर्थापत्तिप्रमाणेन गोः बोधः इति उक्तं। मण्डनाचार्यमते व्यक्तेः बोधः लक्षणारूपप्रमाणेन। इदानीं लक्षणया यदि व्यक्तेः भानं भवति चेत् तस्य शाब्दत्वं परिरक्षितं भवति। यतोहि लक्षणा अपि शब्दस्यैव वृत्तिः अस्ति। अतः शक्तिवृत्त्या यथा भानं तथा लक्षणया अपि शब्देनैव गोः अत्र उपस्थितिः भवितुमर्हति इति एतेषाम् आशयः। अतः तत्र गौः जायते इत्यत्र गोपदेन यदि गोत्वम् उपस्थापितं शक्त्या, तादृशजातौ च उत्पत्तिः, जायते इत्यत्र उत्पत्तिः, नश्यति इत्यत्र नाशः यस्मात् बाधितः, अतः तत्र यस्मात् तत्र अन्वयानुपपत्तिः भवति। अन्वयानुपपत्तिरूप लक्षणाबीजमस्ति इति कृत्वा तत्र लक्षणया एव गोपदेन गोत्वस्य उपस्थितिः जायते। लक्षणाबीजमपि अस्ति, तस्मात् लक्षणा स्वीकर्तुं शक्यते इति एतेषाम् अभिप्रायः। तत्र व्यक्तीनां बहुत्वेन अन्यलभ्यत्वेन च तत्र शक्तेः अकल्पना। भोः, तत्र लक्षणास्वीकारापेक्षया शक्तिमेव स्वीकुर्वन्तु। व्यक्तौ शक्तिरेव अस्तु, कुतः तत्र गुरुभूता लक्षणा आश्रीयते इति चेत् तत्र बाधकद्वयं तैः उद्भावितम्। एकन्तु अनन्त्यमस्ति। व्यक्तौ शक्तिः स्वीक्रियते चेत् अनन्ताः व्यक्तयः, तासु सर्वासु शक्तिः यदि कल्पनीया तर्हि गौरवं भवति इति एकं। द्वितीयञ्च अन्यलभ्यत्वेन इति उक्तम्। अनन्यलभ्यशब्दार्थः इति नियमः वर्तते। अनन्यलभ्यशब्दार्थः यः अन्येन प्रमाणेन न लभ्यते सैव शब्दस्य अर्थः भवति। शब्दस्य अर्थः कः भवति? अन्यप्रमाणेन यः न लभ्यते सैव इदानीं किं भवति? शब्दार्थः भवति, शब्दस्य अर्थः भवति। अत्र लक्षणारूपप्रमाणेनैव इदानीं व्यक्तेः भानं यदि सम्भवति चेत्, लक्षणारूपप्रमाणेनैव यदि व्यक्तेः तत्र भानं सम्भवति चेत् तर्हि तत्र पुनः शक्तिकल्पनायाः अयुक्तत्वात्। शक्तिः यदि अनादितात्पर्येण अनादिपरम्परया यदि शक्तिः तत्र अवगता तर्हि क्लेशः नास्ति। परन्तु यदा शक्तिः कल्प्या भवति, मीमांसकमते तु शक्तिः जातो वर्तते, व्यक्तौ तु शक्तिः तेन नाङ्गीक्रियते। अतः मीमांसकमुद्दिश्य नैयायिकेन तत्र व्यक्तौ शक्तिः कल्पनीया, साधनीया। यदा तम् उद्दिश्य कल्पनीया भवति, कल्पनायान्तु किं भवति? लाघवगौरवविचारः तत्र कर्तव्यः भवति। ततः सति अन्यलभ्यत्वं यस्मादस्य वर्तते, अनन्यलभ्यशब्दार्थः इति नियमसद्भावात् तत्र व्यक्तौ शक्तिः नाङ्गीक्रियते। लक्षणायां तात्पर्यानुपपत्तेरपि लक्षणायां बीजत्वात्। अन्वयानुपपत्तिः अथवा तात्पर्यानुपपत्तिः, प्रकृते तात्पर्यानुपपत्तिस्तु सुतरां भवति इति कृत्वा तदेव तत्र बीजं। यदाहुः मण्डनाचार्याः जातेरस्तित्वनास्तित्वे न हि कश्चिद्विवक्षति नित्यत्वाल्लक्षणीयायाः व्यक्तेस्ते हि विशेषणे इति। तत्र तात्पर्यानुपपत्तिः अपि अवश्यमस्ति। वक्तुः तात्पर्यं कुत्र अस्ति? गोपदस्य गोत्वबोधने तात्पर्यमस्ति। गामानय इत्यत्रापि गोपदस्य कुत्र तात्पर्यं वर्तते? गवि तात्पर्यं वर्तते, क्षम्यतां, गोपदस्य गवि तात्पर्यमस्ति। अतः गामानय इत्यत्र कर्मत्वं गोत्वे बाधितम्, अतः गौः बोधनीया इत्येव वक्तुः इच्छा वर्तते। गौर्बोधनीया इति यस्माद् वक्तुरिच्छा अस्ति, तादृश इच्छायाः अग्रहणे इच्छायाः यदि पूरणं न भवति, इच्छायाः विषयपूरणं यदि न भवति तर्हि किं भवति? तात्पर्यस्य अनुपपत्तिः तत्र भवति। अतः तादृशतात्पर्यानुपपत्त्या किं स्वीक्रियते? गवि लक्षणा स्वीक्रियते। तादृशतात्पर्यानुपपत्त्या गविलक्षणा स्वीक्रियते। यत्र गौरस्ति इत्युच्यते, यत्र गौः अस्ति इत्युच्यते तत्र तु किं भवति? गोत्वस्यैव अस्तित्वं सम्भवति, गोत्वे अस्तित्वं न बाधितम्। अतः गौरस्ति इत्यत्र गोत्वस्यैव तत्र अस्तित्वं स्वीक्रियते। इदानीं
भवत्या पृष्टमिति कृत्वा प्रसङ्गात् वदामि। मीमांसकनये तावत् कर्मत्वम् एव तत्र बाधितमिति स्वीक्रियते। कर्मत्वमेव तत्र जातो बाधितमिति स्वीक्रियते। परन्तु अन्यकारकं यद्वर्तते, करणत्वकारकं यद्वर्तते, तादृशकरणकारकं तावत् कुत्र भवति? जातौ अपि स्वीक्रियते। इदानीम् उदाहरणार्थं यत्र द्वितीया प्रयुज्यते, व्रीहीन् प्रोक्षति, व्रीहीन् प्रोक्षति अथवा व्रीहीन् अवहन्ति इति स्वीकरोतु। व्रीहीन् अवहन्ति इत्यत्र व्रीहीणां तत्र अवघातः विहितः अस्ति। व्रीहीणां तत्र कुट्टनम् अवघातः तत्र विहितः अस्ति। तत्र व्रीहीन् इति व्रीहिशब्दोत्तरं द्वितीया अस्ति। द्वितीयायाः कर्मत्वमर्थः, तच्च कर्मत्वं जातौ बाधितं, जातौ तत्र कर्मत्वं बाधितम्, उद्देश्यत्वं तत्र तस्य बाधितं भवति। तादृश अवघातनिरूपितकर्मत्वं जातौ कर्तुं न शक्यते। जातिमादाय तस्य कुट्टनं कर्तुं न शक्यते, जातेः अवघातः कर्तुं न शक्यते इति कृत्वा तत्र यत् कर्मत्वं व्रीहिनिष्ठं कर्मत्वं बाधितं भवति। तृतीयास्थले व्रीहिभिर्यजेत इति अपरं वाक्यमस्ति। व्रीहिभिः यजेत इति, व्रीहिभिः यजेत इति यद्वाक्यं वर्तते तत्र तृतीया बोधिता, तृतीयया च करणत्वं बुध्यते। तच्च करणत्वं कस्य इत्युक्तौ केवलव्रीहिव्यक्तेः एव न, किन्तु व्रीहित्वजातेरपि। व्रीहित्वजातिः तथा च तस्य आकृतिः तथा च तत् अवयवः, नाम व्रीहिजातिः व्यक्तिः तदवयवः, त्रयाणामपि तत्र साधनत्वं बुध्यते इति अङ्गीक्रियते मीमांसकैः। भट्टदीपिकायां जैमिनिऋषिभिः तत्र सूत्रेपि पञ्चमाध्याये अयं विषयः निरूपितः। एवञ्च किं जातं, साधनत्वं करणत्वं यद्वर्तते तच्च करणत्वं कस्य सम्भवति? जातेः अपि सम्भवति। तत्र व्रीहिभिर्यजेत इत्यत्र व्रीहिशब्दस्य व्रीहौ लक्षणा वा अर्थापत्तिर्वा नापेक्षते। शुद्धशक्त्या एव व्रीहिशब्दस्य व्रीहित्वे एव शक्तिः व्रीहित्वे एव वर्तते। व्रीहिशब्देन व्रीहित्वमेव बुध्यते। व्रीहित्वनिष्ठं करणत्वम् इत्येव तत्र बोधः। करणत्वे व्रीहित्वनिष्ठत्वं न बाधितं। यथा व्रीहित्वनिष्ठत्वं कर्मत्वे बाधितमिति कृत्वा व्रीहिः तत्र लक्ष्यते, व्यक्तिः यथा लक्ष्यते, तथा व्रीहिभिर्यजेत इत्यत्र व्रीहिनिष्ठत्वं करणत्वे अबाधितमेव। अतः करणत्वादिकारकेषु जातौ एव शक्तिः स्वीक्रियते। व्यक्तिपर्यन्तं तत्र अनुधावनस्य अपेक्षा एव नास्ति, बीजमपि नास्ति। तत्र तात्पर्यानुपपत्तिर्वा अन्वयानुपपत्तिर्वा नास्ति इति मण्डनाचार्यमतं। जातेरस्तित्वनास्तित्वे न हि कश्चिद् विवक्षति, नित्यत्वाल्लक्षणीयायाः व्यक्तेस्ते हि विशेषणे इति। तदपि तुच्छम्, इदं मतमपि तत्र निराक्रियते। व्यक्तिं विना आकृतायां गोत्वादिजातौ गवादिपदस्य मुख्यप्रयोगाभावेन तन्मात्रस्य अशक्यत्वे तद्वति गवादौ लक्षणायाः वक्तुम् अशक्यत्वात् शक्यसम्बन्धस्य एव लक्षणात्वात्। तत्र व्यक्तिं विना केवलजातिः कदाचित् उपस्थिता भवति वा? नैव भवति। व्यक्तिं विना तु कदाचिदपि जातिः उपस्थिता न भवति। तर्हि व्यक्तिं विना आकृतायां गोत्वादिजातौ गवादिपदस्य मुख्यप्रयोगः नास्ति, मुख्यतया प्रयोगः नास्ति। नाम शक्तिवृत्त्या गोपदेन शुद्धगोत्वस्य भानं भवतु इति कदाचित् प्रयोगः अस्ति वा? न शक्यते। गोव्यक्तिद्वारा एव, नाम गोनिष्ठतया एव गोत्वस्य भानं भवति। गोनिष्ठतया एव गोत्वस्य भानं भवति। गां विना, गोः उपस्थितिं विना गाम् अनन्तर्भाव्य केवलगोत्वस्य तत्र भानार्थं गोपदस्य तत्र मुख्यावृत्तिः नास्ति। अतः तन्मात्रस्य अशक्यत्वे यदा गोत्वमात्रं शक्यं न भवति तर्हि शक्तिः तत्र न निश्चिता। गोपदस्य गोत्वे शक्तिः न निश्चिता। यदि तत्र शक्तिः निश्चिता स्यात् तर्हि शक्यसम्बन्धरूपलक्षणा गवि वक्तुं शक्येत। गोत्वे यदि शक्तिः तत्र यदि सिद्धा स्यात् तर्हि शक्यसम्बन्धः गवासः अस्ति इति कृत्वा गवि लक्षणा वक्तुं शक्येत। शक्तेरेव अभावात्, गोपदस्य गोत्वे शक्तेरेव अभावात् गवि लक्षणा अपि वक्तुं न शक्यते। गवि लक्षणा अपि वक्तुं न शक्यते। तद्वति गवादौ लक्षणायाः वक्तुम् अशक्यत्वात्
शक्यसम्बन्धस्यैव लक्षणात्वात्। न च गोरन्यः महिषः इत्यादौ पञ्चम्यर्थे अवधित्वे प्रतियोगित्वे वा स्वावच्छेद्यत्वसम्बन्धेन शुद्धस्य गोत्वादेः अन्वयात् तथाविधस्थले एव जातो मुख्यप्रयोगः। तत्र पञ्चम्याः स्वार्थे अवधित्वादौ स्वनिष्ठगोत्वावच्छेद्यत्वसंसर्गेण प्रकृत्यर्थस्य गवादेः अन्वयबोधकत्वात्। पञ्चम्याः स्वार्थे अवधित्वादौ स्वनिष्ठगोत्वावच्छेद्यत्वसंसर्गेण स्वनिष्ठगोत्वावच्छेद्यत्वसंसर्गेण प्रकृत्यर्थस्य गवादेः अन्वयबोधकत्वात्। अन्यथा गोगोत्वयोः भक्तिशक्तिभ्यां गोपदेन बोधने वृत्तिद्वयस्य योगपद्यापत्तेः। गौरन्यः महिषः इति तत्र प्रयोगः वर्तते। गौः अन्यः, गौरन्यः इत्युक्तौ तत्र पञ्चमी अस्ति। गोः सकाशात् भिन्ना महिषी इति तत्र बोधेच्छा वर्तते। अत्र पञ्चम्यर्थः भवति अवधित्वं वा प्रतियोगित्वं वा। भेदः यः अस्ति सः गोः सकाशात् अथवा गोप्रतियोगिकभेदः महिष्याम्। अवधित्वम् इति सामान्यतः, प्रतियोगित्वम् इति नैयायिकोक्तार्थः। अतः अवधित्वे प्रतियोगित्वे वा स्वावच्छेद्यत्वसम्बन्धेन स्वं गोत्वं स्वावच्छेद्यत्वसम्बन्धेन शुद्धस्य गोत्वादेः अन्वयात्। शुद्धगोत्वमेव तत्र किम् अन्वीयते इति तत्र शङ्कते सः। भवता किमुक्तं, गोत्वस्य क्वापि शुद्धगोत्वस्य क्वापि भानं नास्ति इत्युक्तं, परन्तु अत्र गोत्वस्यैव भानमस्ति। गोशब्देन केवल गोत्वस्यैव भानं भवति। तादृशगोत्वस्यैव स्वावच्छेद्यत्वसम्बन्धेन प्रतियोगितायाम् अन्वयः भवति। प्रतियोगिता या वर्तते, गोः भेदः उच्यते। गोभेदस्य प्रतियोगी भवति गौः, प्रतियोगिता गवि। तस्यां प्रतियोगितायां गोत्वावच्छिन्नत्वम् अस्ति। तस्यां प्रतियोगितायाम् अवच्छेदकं भवति गोत्वं, प्रतियोगितावच्छेदकं भवति गोत्वं। गोत्वं यदि अवच्छेदकं चेत् प्रतियोगिता गोत्वावच्छिन्ना भवति। तर्हि प्रतियोगितायां गोत्वस्य केन सम्बन्धेन अन्वयः? स्वावच्छेद्यत्वसम्बन्धेन। स्वं गोत्वं तदवच्छेद्यत्वं च प्रतियोगितायां। तर्हि पञ्चम्यर्थप्रतियोगितायां गोत्वस्य साक्षादन्वयः दृष्टः। गोः तत्र भानं नापेक्षते। तर्हि स्वावच्छेद्यत्वसम्बन्धेन गोत्वस्य तत्र भानं वर्तते इति शुद्धस्य गोत्वादेः अन्वयात् तथाविधस्थले एव जातो मुख्यप्रयोगः। तत्रैव इदानीं जातेः मुख्यप्रयोगः वर्तते इति तत्र पूर्वपक्षी शङ्कते। तत्र उक्तं न च मुख्यप्रयोगः जातौ। कुतः? तत्र पञ्चम्याः स्वार्थे अवधित्वादौ स्वनिष्ठगोत्वावच्छेद्यत्वसंसर्गेण प्रकृत्यर्थस्य गवादेः अन्वयबोधकत्वात्। तत्र स्वावच्छेद्यत्वसम्बन्धेन प्रतियोगितायाम् अन्वयः नास्ति, किन्तु स्वनिष्ठगोत्वावच्छेद्यत्वसम्बन्धेन स्वं गौः स्वनिष्ठा भवति गोत्वजातिः, स्वनिष्ठं भवति गोत्वजातिः गोत्वं, तदवच्छेद्यत्वं च प्रतियोगितायाम् अस्ति। अतः केवलं स्वावच्छेद्यत्वसम्बन्धेन तत्र बोधः नास्ति, किन्तु स्वनिष्ठावच्छेद्यत्वसम्बन्धेन। अतः गोशब्देन कस्य बोधः जातः? गोरेव बोधः। गोशब्देन कस्य बोधः जातः? इदानीं निराकरणं क्रियते। सः पूर्वपक्षः समाप्तः, तस्य इदानीं समाधानमुच्यते। तत्र पञ्चम्याः इति तत्र इति आरभ्य न हि इति खण्डितं, न च मुख्यप्रयोगः इति तस्य निराकरणं कृतं। तत्र हेतुः उच्यते, तत्र पञ्चम्याः स्वार्थे अवधित्वादौ, पञ्चम्यर्थः अस्ति अवधित्वम् अथवा प्रतियोगित्वं, तत्र स्वनिष्ठगोत्वावच्छेद्यत्वसंसर्गेण स्वं गौः स्वनिष्ठं गोत्वं तदवच्छेद्यत्वसंसर्गेण प्रकृत्यर्थस्य गवादेः अन्वयबोधकत्वात्। प्रकृत्यर्थगवादेः एव तत्र अन्वयबोधः जायते। अन्यथा गोगोत्वयोः भक्तिशक्तिभ्यां तत्र बुद्धिद्वयस्य योगपद्यापत्तिः स्यात्। गोशब्देन तत्र शक्त्या कस्य उपस्थितिः? गोत्वस्य। तव मते
गोपदेन इदानीं शक्त्या कस्य उपस्थितिः गोत्वस्य, लक्षणया कस्य उपस्थितिः गवि, लक्षणया कस्य उपस्थितिः भवति गोः उपस्थितिः भवति। तर्हि तत्र गोशब्देन गोत्वांशः शक्त्या उपस्थाप्यते, गवांशः लक्षणया उपस्थाप्यते। तर्हि एकमेव पदं द्वाभ्यां वृत्तिभ्याम् अर्थद्वयं युगपद् उपस्थापयेत् इति तु न सम्भवति। सकृदुच्चरितशब्दः एकया वृत्त्या एकमेव अर्थम् उपस्थापयति। सकृदुच्चरितगोशब्दः यः वर्तते सः गोशब्दः शक्तिवृत्त्या गोत्वम् उपस्थापयति, लक्षणावृत्त्या गाम् उपस्थापयति इति स्यात् तव मते। अतः तत्र उभयत्रापि शक्तिरेव स्वीकर्तव्या, गोत्वविशिष्टगवि शक्तिरेव स्वीकर्तव्या, न तु अंशे लक्षणा अंशे शक्तिः। भक्तिशक्तिभ्याम् इति उक्तं। भक्तिः नाम अमुख्य लक्षणा इति, नाम भाक्तप्रयोगः इति व्यवहारः क्रियते। भाक्तं नाम किं? मुख्यवृत्तिभिन्नवृत्त्या यदा प्रयोगः भवति तदा भाक्तप्रयोगः इति उच्यते। वस्तुतस्तु शुद्धस्य गोत्वादेः शाब्दधीप्रकारतायाः समवायावच्छिन्नत्वनियमात् तस्य अवधित्वादौ स्वावच्छेद्यत्वादिसम्बन्धेन अन्वयः दुर्घटः एव। शुद्धस्य गोत्वादेः शाब्दधीप्रकारतायाः, शाब्दबुद्धौ प्रकारविधिः किं भासते? गोत्वमेव भासते। तादृशगोत्वादेः समवायावच्छिन्नत्वनियमात्, गोत्वं तत्र केन सम्बन्धेन भासते? समवायसम्बन्धेनैव भासते। अतः समवायावच्छिन्नत्वनियमात् तस्य अवधित्वादौ स्वावच्छेद्यत्वादिसम्बन्धेन अन्वयः नैव सम्भवति। भवता किमुक्तं? गोत्वं तत्र प्रतियोगितायां भासते, पञ्चम्यर्थप्रतियोगितायां भासते, स्वावच्छेद्यत्वसम्बन्धेन भासते इत्यादिकं भवता निरूपितं। तेन सम्बन्धेन जातेः तत्र भानं नास्त्येव। समवायेनेव गवांशे एव गोत्वस्य भानं वर्तते, न तु प्रतियोगितांशे स्वावच्छेद्यत्वसम्बन्धेन गोत्वादेः भानं। द्रव्यं घटः इत्यादि प्रतीतेः समवायेन प्रमात्वानुरोधात् घटत्वादिजातेः नानात्वोपगमात्। द्रव्यं घटः इत्यादि प्रतीतेः समवायेन प्रमात्वानुरोधात् घटत्वादिजातेः नानात्वोपगमात्। तत्र द्रव्यं घटः इत्युक्तौ द्रव्यं घटः इति नार्थः। द्रव्यम् इति एका प्रतीतिः, घटः इति प्रतीतिः, प्रतीतिद्वयं तत्र विवक्षितमस्ति। द्रव्यं घटः इत्यादि प्रतीतेः समवायेन तत्र प्रमात्वानुरोधात् तत्र प्रकारविधिया किं भासते? घटत्वं द्रव्यत्वं प्रकारविधिया भासते। घटत्वादिजातेः इति आदिशब्देन द्रव्यत्वस्य ग्रहणं, घटत्वद्रव्यत्वादि जातेः नानात्वोपगमात्। स्थापयामः। अत्र प्रभाकरमतमारभ्यते। कश्चन घट्टः भवति। श्वः प्रातः।